श्रीमद्भागवतं चतुर्थस्कन्धः अद एकोविंशोऽध्यायः 24 श्लोकः। य उत्तरेद्गरं राजा प्रजाधर्मेष्व शिक्षयन् प्रजानां शमनं भुङ्क्ते बकं च स्वं जगाति सग तत्प्रजा भद्रुबिण्डार्थं स्वार्थमेवानशूयवग गुरुतादोक्षजदीयस्तर्ये मे अनुग्रहकृतः यूयं तदनुमोदत्वं पितृदेवर्षयो मलाः कर्तुशास्तुरनुज्ञातोस्तुल्यं यत्प्रेत तत्फलम् अस्ति यज्ञपतिर्नाम केषाञ्चिदर्घसत्तमाः इहामुत्र च लक्ष्यन्ते ज्योत्स्नावद्य क्वचिद्भुवः मनोरुद्धानपादस्य ध्रुवस्याभिमकीपतेः प्रियव्रतस्य राजर्षेरङ्गस्यास्मद्विदुः ईदृशानामदान् येषाम् अजस्य च भवस्य च प्रक्रादस्य पदे चापि कृत्यमस्ति कदा पृता दौहित्राधीनृते मृत्यो शोच्याधर्मविमोहितान् वर्गस्वर्गापवर्गाणां प्रायेणैकात्म हेतुना यत्पादशोभाभिरुषिस्तमस्मिनामशेज जन्मोपजितं पदं दियग मलं दियग सत्यक्षिणोद्यन् वकमेदति सति यदा पदाङ्गुष्ठविनिसृता चरित विनिर्दुता शेषमनोमलभुमान् अशङ्गविज्ञानविशेषवीर्यवान् यदङ्घ्रिमूले कृतकेतनः पुनः न संसृतिं क्लेशवगां प्रपद्यते तमेव यूयं भजदात्मवृद्धिभिः मनोवचक्काय गुणैः स्वकर्मभिः अमायिन कामदुघाङ्घ्रिपङ्कजं यदाधिकार वशितार्थसिद्धयः अशाविकानेक गुणागुणोद्वर मृदक्विदद्रव्यगुणक्रियोक्तिभिः सम्पद्यतेदाशय लिङ्गनामभिः विशुद्धविज्ञानगणस्वरूपतः प्रधानकालाशय धर्मसङ्ग्रहे शरीर एष प्रतिपद्य चेतना क्रियाबलत्वेन विभुर्विभाव्यते यदा नरो दारुष तद्गुणात्मकः अहो ममामि वितरन्ति अनुग्रहं हरिं गुरुं यज्ञभुजामतीश्वरं स्वधर्मयोगेन यजन्ति मामका निरन्तरं क्षोणितले दृढव्रताः मा जातु तेजप्रभवेन्मकर्दिभिः यदीक्षया तपसा विद्यया च ते दीप्यमाने जितदेवदानां कुले स्वयं राजकुलाद्विजाना ब्रह्मण्यदेव पुरुषः पुरातनो नित्यं हरियच्चरणाभिवन्दनात् अवालक्ष्मीमनभागिनीं यशो जगत्पवित्रं च महत्तमाग्रणीः यत्सेवया शेषकुकाशयस्वरात् विभ्रप्रियस्तुष्यति काममीश्वरः तदेव तद्धर्मपरै विनीतैः सर्वात्मना ब्रह्मकुलं निषेव्यता पुमाण्डपेता नदिवेलमात्मनः प्रसीदतोऽत्यन्तसमं स्वतस्वयं यन्नित्यसम्बन्धनिषेवया ततः परं किमत्रास्ति मुखं कविर्भुजा अश्नाद्यनन्द खलु तत्त्वकोवितै श्रद्धाकुतं यन्मुखयज्ञनामभिः न वै तथा चेतनया बहिष्कृते कुतासने पारमहंस्य भव्यगुः यद्ब्रह्म नित्यं विरजं सनातनं श्रद्धातभो मङ्गल मौनशंयमैः समाधिना विप्रदिहातदृष्टये यत्प्रेदमादर्श इवावभाषते तेषामहं पादसरोजुरेणम् आर्यावहैयादि किरीटमाययुः यं नित्यया बिभ्रद आशुभावं नश्यत्यमं सर्वगुणा भजन्ते गुणायनं शीलधनं कृतज्ञं वृद्धाश्रयं सम्पृणतेनुसम्पदः प्रसीदता ब्रह्मकुलां पवां च जनार्दन सानुसरच्चमक्यं मैत्रेय उवाच इति ब्रुवाणं नृपतिं पितृदेवद्विजातयः दुष्टवोत्कृष्टमनसः साधुवादेन साधवः पुत्रेण जयते लोकानिति सत्यवती सुतिः ब्रह्मदण्डकदभावो यद्वेनो अत्यधरत्तमः हिरण्यकशिपुच्चापि भगवन्निन्दया तमः विविक्षुरद्यगादिशूनो प्रह्लादस्यानुभावतः